अनन्तरं सारूप्यं इति आदित्यो यूपः इति वाक्यम् अत्र विषयवाक्यं सारूप्यं गौणनिमित्तम् तत्र वदति सारूप्यं किल सर्वत्र वर्तते सरूपत्वं किल अग्निः वै ब्राह्मण इत्यत्रापि सारूप्यमस्ति यजमानः प्रस्तरः इत्यत्रापि सारूप्यमस्ति कः विशेषः अत्र आदित्यो यूपः इत्यत्र इति चेत् अत्र सारूप्यम् इत्यनेन चक्षुर्ग्राह्यं तेजस्वित्वादिकं विवक्ष्यते तत्र यूपे घृताञ्जनादिना तत्र तेजस्वित्वम् आयाति घृतात्तत्वं यदि भवति इदानीं तेजस्वित्वम् आयाति इति परन्तु अत्र वदति अन्यत्र सत्यनिष्ठगुणः स्वसमानजातीयगुणवत्तासम्बन्धेन प्रकारः शक्यनिष्ठः क्रूरत्वादिः स्वसमानजातीयगुणवत्तासम्बन्धेन देवदत्ते प्रकारः तत्र सारूप्यस्य प्रकारत्वं नास्ति सारूप्यं सम्बन्धः सारूप्यं नाम स्वसमानजातीयत्वगणितम् स्वसमानजातीयत्वगणितम् यत् सारूप्यं तत् संसर्गकोटौ प्रविष्टम् तत् संसर्गकोटौ प्रविष्टम् इह तु शक्यनिष्ठगुणसजातीयगुणवत्त्वं सारूप्यम् शक्यनिष्ठगुणसजातीयगुणवत्त्वं सारूप्यम् तत् समवायसम्बन्धेन प्रकारः शक्यनिष्ठगुणसजातीयगुणवत्त्वं सारूप्यम् पश्यन्तु शक्यनिष्ठगुणः स्वसमानजातीयगुणवत्त्वसम्बन्धेन तत्र प्रकारः अत्र तु सत्यनिष्ठगुणसजातीयगुणः एव प्रकारः तत्र संसर्गः स्वसमानजातीयगुणवत्त्वम् अत्र तु संसर्गः केवलं समवायसम्बन्धः भाटैः समवायसम्बन्धः न स्वीक्रियताम् परन्तु समवायस्थाने किञ्चित् भवति किल तदेव निमित्तम् इति विशेषः